आदरणीय प्राचार्य, माननीय शिक्षिका, आदरणीय अतिथय तथा मम प्रिय मित्राणि, अहं भव्या देसाई सप्तमकक्षाया छात्रा हैप्पी हॉर्जन स्कूल इत्यस्याः विद्यालयस्य प्रतिनिधित्वेन भवता समक्षं स्वातन्त्र्यदिवसस्य शुभावसरे किञ्चित् वक्तुम् इच्छामि। अतः भारतस्य 80तम स्वातन्त्र्यदिवसम् उत्साहेन गौरवेण च आचरामः। अस्माकं देशः बहुना वीराणां त्यागेन परिश्रमेण च बलिदानेन स्वातन्त्र्यं प्राप्तवान्। भारतदेशस्य विविधताया एकताया श्रेष्ठम् उदाहरणम् अस्ति। सदैव सत्यं, शान्ति, अनुशासनं, स्वच्छता, देशभक्ति च पालनं कर्तव्यम्। आगच्छतु सर्वे प्रतिज्ञानीमहे। वयं भारतमातुः गौरवे वर्धयिष्यामः। सदैव राष्ट्रहिताय कार्यं करिष्यामि। अन्ते अहं सर्वान् स्वातन्त्र्यदिवसस्य शुभकामनाः ददामि। धन्यवाद। भारत माता की जय।